श्रीहरये नमः। श्रीमद्भागवतमाहात्म्यम् अथ पञ्चमोऽध्यायः। सूत उवाच पितर्युपरते तेन जननी ताडिता भृशं क्व वित्तं तिष्ठति ब्रूहि हनिष्ये लत्तया न चेत् इति तद्वाक्यसन्त्रासात् जनन्या पुत्रदुःखतः कूपे पातकृतो रात्रौ तेन सा निधनं गता। गोकर्णस्तीर्थयात्रार्थं निर्गतो योगसंस्थितः न दुःखं न सुखं तस्य न वैरी नापि बान्धवः। दुन्दुकारी गृहे तिष्ठत् पञ्चपण्यवधूव्रतः अद्यग्रकर्मकर्ता च तत्पोषणविमूढधीः। एकदा कुलटास्तास्तु भूषणान्यभिलिप्सवः तदर्थं निर्गतो गेहात् कामान्धो मृत्युमस्मरन् यतस्ततश्च संहृत्य वित्तं वेश्म पुनर्गतः ताभ्यो यच्छत्सु वस्त्राणि भूषणानि कियन्ति च बहुवित्तचयं दृष्ट्वा रात्रौ नार्यो व्यचारयन् चौर्यं करोत्यसौ नित्यम् अतो राजा ग्रहीष्यति वित्तं हृत्वा पुनश्चैनं मारयिष्यति निश्चितम् अतोऽर्थगुप्तये गूढम् अस्माभिः किं न हन्यते निहत्यैनं गृहीत्वार्तं यास्यामो यत्र कुत्रचित् इति ता निश्चयं कृत्वा सुप्तं सम्पद्य रश्मिभिः पाशं कण्ठे निधायास्य तन्मृत्युमुपचक्रमुः त्वरितं न ममारासौ चिन्तायुक्तास्तदाभवन् तप्ताङ्गारसमूहांश्च तन्मुखे हि विचिक्षिपुः अग्निज्वालादिदुःखेन व्याकुलो निधनं गतः तं देहं ममुचोर्गर्ते प्रायः साहसिका स्त्रियः न ज्ञातं तत्र रहस्यं तु केनापीदं तथैव च लोकैः पृष्टा वदन्ति स्म दूरं यातः प्रियो हिनः आगमिष्यति वर्षेऽस्मिन् वित्तलोभविकर्षितः स्त्रीणां नैव तु विश्वासं दुष्टानां कारयेद्भुतः विश्वासे यस्थितो मूढः स दुःखैः परिभूयते सुधामयं वचो यासां कामिनां रसवर्धनं हृदयं क्षुरधाराभं प्रियः को नाम योषितां संहृत्य वित्तं तायाताः कुलटा बहुभर्तृकाः दुन्दुकारी बभूवात महान् प्रेतः कुकर्मतः वात्यारूपधरो नित्यं धावन् दशदिशोऽन्तरं शीतातपपरिक्लिष्टो निराहारः पिपासितः न लेभे शरणं क्वापि हादैवेति मुहुर्वदन् कियत्कालेन गोकर्णो मृतं लोकादबुध्यत अनाथं तं विदित्वैव गयाश्राद्धमचीकरत् यस्मिन् तीर्थे तु संयाति तत्र श्राद्धमवर्तयत् एवं भ्रमन् स गोकर्णः स्वपुरं समुपेयिवान् रात्रौ गृहाङ्गणे स्वप्तुम् आहतो लक्षितः परैः तत्र सुप्तं स विज्ञाय दुन्दुकारी स्वबान्धवं निशीते दर्शयामास महारौद्रतरं वपुः सकृन्मेषः सकृद्दस्ति सकृच्च महिषोऽभवत् सकृदिन्द्रः सकृच्छाग्निः पुनश्च पुरुषोऽभवत् वैपरीत्यमिदं दृष्ट्वा गोकर्णो धैर्यसंयुतः अयं दुर्गतिकः कोऽपि निश्चित्याततमब्रवीत् गोकर्ण उवाच कस्त्वमुग्रतरो रात्रौ कुतो यातो दशामि किं वा प्रेतपिशाचो वा राक्षसोऽसीति शंसनः सूत उवाच एवं पृष्टस्तदा तेन रुरोधोच्चैः पुनः पुनः अशक्तो वचनोच्चारे संज्ञामात्रं चकारः ततोऽञ्जलौ जलं कृत्वा गोकर्णस्तमुदैरयत् तत्सेकहतपापोऽसौ प्रवक्तुमुपचक्रमे प्रेत उवाच अहं भ्राता त्वदीयोऽस्मि दुन्दुकारीति नामतः
स्वकीयेनैव दोषेण ब्रह्मत्वं नाशितं मया कर्मणो नास्ति संख्या मे महाज्ञाने विवर्तिनः लोकानां हिंसकः सोऽहं स्त्रीभिर्दुःखेन मारितः अतः प्रेतत्वमापन्नो दुर्दशां च वहाम्यहं वाताहारेण जीवामि दैवादीनफलोदयात् अहो बन्धो कृपासिन्धो भ्रातर्मामाशु मोचय गोकर्णो वचनं श्रुत्वा तस्मै वाक्यमताब्रवीत् गोकर्ण उवाच त्वदर्थं तु गयापिण्डो मया दत्तो विधानतः तत्कथं नैव मुक्तोऽसि ममाश्चर्यमिदं महत् गयाश्राद्धानमुक्तिश्चेत् उपायो न परस्त्विह किं विधेयं मया प्रेत तत्त्वं वद सविस्तरम् प्रेत उवाच गयाश्राद्धशतेनापि मुक्तिर्मे न भविष्यति उपायमपरं कञ्चित् त्वं विचारय साम्प्रतम् इति तद्वाक्यमाकर्ण्य गोकर्णो विस्मयं गतः शतश्राद्धैर्न मुक्तिश्चेत् असाध्यं मोचनं तव इदानीं तु निजं स्थानम् आतिष्ठ प्रेतनिर्भयः त्वन्मुक्तिसाधकं किञ्चित् आचरिष्ये विचार्य च दुन्दुकारी निजस्थानं तेनादिष्टस्ततो गतः गोकर्णश्चिन्तयामास तां रात्रिं न ददद्यगात् प्रातस्तमागतं दृष्ट्वा लोकाः प्रीत्या समागताः तत्सर्वं कथितं तेन यज्जातं च यथा निशि विद्वांसो योगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः तन्मुक्तिं नैव ते पश्यन्तः शास्त्रसञ्चयान् ततः सर्वैः सूर्यवाक्यं तन्मुक्तौ स्थापितं परं गोकर्णस्तम्भनं चक्रे सूर्यवेगस्य वै तदा तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकं तच्छ्रुत्वा दूरतः सूर्यः स्फुटमित्यभ्यभाषत श्रीमद्भागवतान्मुक्तिः सप्ताहं वाचनं कुरु इति सूर्य वचः सर्वैः धर्मरूपं तु विश्रुतं सर्वे ब्रुवन् प्रयत्नेन कर्तव्यं सुकरं त्विदं गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः तत्र संश्रवणार्थाय देशग्रामाज्जनाययुः पङ्क्वन्दवृद्धमन्दाश्च तेऽपि पापक्षयाय वै समाजस्तु महाञ्जातो देवविस्मयकारकः यदैवासनमास्ताय गोकर्णो कथयत्कथां सप्रेतोऽपि तदा यातः स्थानं पश्यन्नितस्ततः सप्तग्रन्थियुतं तत्रापश्यत् कीचकम् उच्छ्रितो तन्मूलच्छिद्रमाविश्य श्रवणार्थं स्थितो ह्यसौ वातरूपी स्थितिं कर्तुम् अशक्तो वंशमाविशत् वैष्णवं ब्राह्मणं मुख्यं श्रोतारं परिकल्प्य सः प्रथमस्कन्धतः स्पष्टम् आख्यानं धेनुजोऽकरोत् दिनान्ते रक्षिता गाता तदा चित्रं बभूवः वंशैकग्रन्थिभेदोऽभूत् सशब्दं पश्यतां सताम् द्वितीयेन हि तथा सायं द्वितीयग्रन्थिभेदनं तृतीयेन हि तथा सायं तृतीयग्रन्थिभेदनम् एवं सप्तदिनैश्चैव सप्तग्रन्थिविभेदनं कृत्वा स द्वादशस्कन्ध श्रवणात् प्रेततां जहौ।